सर्वकारेण संसदः उभयोः सदनयोः सुचारु सञ्चालनार्थं सर्वेषां राजनीतिकदलानां सहयोगः भवतु इति धिया अद्य सर्वदलीयम् उपवेशनम् आकारितमस्ति। राज्यसभायाः सभापतिः एम वेंकैया नायडुः उच्चसदने विभिन्नदलानां नेतॄणाम् उपवेशनम् आकारितवान्। राष्ट्रपतेः निर्वाचनात् प्राक् भारतीय जनता पार्टी इति दलेन पश्चिम बंगालस्य राज्यपालः जगदीप धनखडः उपराष्ट्रपति पदस्य कृते एनडीए इति राष्ट्रिय जनतांत्रिक संयुतेः प्रत्याशी घोषितः। भारतेन कोविड महामार्याः विरोधे प्रवर्तिते युद्धे एकं नूतनं स्थानम् अधिगतम् अस्ति। भारतं 200 कोटिमितानां जनानां कोविड सूच्यौषधीकरणस्य उपलब्धिः प्रयासः अधिगताः। परमाणु वार्ता विवादस्य मध्ये ईरान देशस्य बृहत्तम पदक्षेपः। पूर्व विदेश मंत्रिणा माइक पॉम्पियो सहिता 61 अमेरिकीय जनाः प्रतिबन्धिताः। जनवर्याम् अपि ईरान देशेन 51 अमेरिकीय जनाः आसन् प्रतिबन्धिताः। सिंगापुर ओपन बैडमिंटन टूर्नामेंट इति महिला एकल स्पर्धा श्रृंखलायाः अन्त्यचक्रे अद्य पीवी सिन्धुः चीनदेशस्य वांग ची यी इत्यनया सह योत्स्यति। उपान्त्यचक्रे ह्यः सिन्धुः जापानस्य सायना कावाकामिं पराजितवती आसीत्। भारत इंग्लैंडयोः मध्ये तिसृणाम् एकदिवसीय क्रिकेट स्पर्धानां श्रृंखलायाः अन्त्यचक्रीयं द्वन्द्वम् अद्य मैनचेस्टर इत्यस्य ओल्ड ट्रैफर्ड स्टेडियम इति क्रीडाङ्गणे भविष्यति संघट्टः। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। सर्वकारेण संसदः उभयोः सदनयोः सुचारु सञ्चालनार्थं सर्वेषां राजनीतिकदलानां सहयोगः भवतु इति धिया अद्य सर्वदलीयम् उपवेशनम् आकारितमस्ति। राज्यसभायाः सभापतिः एम वेंकैया नायडुः उच्चसदने विभिन्नदलानां नेतॄणाम् उपवेशनम् आकारितवान् अस्ति। संसदः प्राविड् सत्रं सोमवासरात् प्रारभ्य अगस्त 12 यावत् चलिष्यति। अस्य सत्रस्य अवसरे 18 उपवेशनानि भविष्यन्ति। राष्ट्रपतेः उपराष्ट्रपतेश्च निर्वाचनकारणेन एतद् अतिशय महत्वपूर्ण सत्रं भविष्यति। राष्ट्रपतेः निर्वाचनं सोमवासरे भविष्यति, तत्रैव उपराष्ट्रपतेः निर्वाचनम् अगस्त 6 भविष्यति। भारतीय जनता पार्टी इति दलेन पश्चिम बंगालस्य राज्यपालः जगदीप धनखडः उपराष्ट्रपति पदस्य कृते एनडीए इति राष्ट्रिय जनतांत्रिक संयुतेः प्रत्याशी घोषितः अस्ति। नवदिल्ल्यां भाजपादलस्य संसदीय समितेः उपवेशनस्य अवसरे एषः निर्णयः स्वीकृतः। उपवेशने प्रधानमंत्री श्री नरेंद्र मोदी, भाजपादलस्य अध्यक्षः जगत प्रकाश नड्डा, गृहमंत्री अमित शाह, रक्षामंत्री राजनाथ सिंह अन्ये च वरिष्ठाः नेतारः उपस्थिताः आसन्। सभी नामों पर गौर करने के बाद हम सब लोग और भारतीय जनता पार्टी की संसदीय बोर्ड इस निष्कर्ष पर पहुंची है कि उपराष्ट्रपति पद के लिए भारतीय जनता पार्टी और एनडीए के प्रत्याशी के रूप में हमारे किसान पुत्र श्री जगदीप धनखड़ जी को अपना प्रत्याशी के रूप में घोषित करते हैं। हम सब लोग जानते हैं कि जगदीप धनखड़ जी वेस्ट बंगाल के अभी गवर्नर हैं और लगभग 3 दशक तक सार्वजनिक जीवन में इन्होंने काम किया है। पश्चिम बंगालस्य राज्यपालस्य जगदीप धनखडस्य एनडीए संयुतेः उपराष्ट्रपति पदस्य प्रत्याशित्वेन घोषणानन्तरं प्रधानमन्त्रिणा श्री नरेंद्र मोदिना ट्वीट सन्देशः लिखितः।
कृषकपुत्रः जगदीप धनखड़ः स्वीय विनम्रतायै अभिज्ञायते। तस्य पार्श्वे विधिविधायि कार्याणां गहनं ज्ञानमस्ति। राज्यपालपदस्य अनुभवः अस्ति। अमुना सर्वदा कृषक, युवक, महिला वंचितजनानां कल्याणार्थम् एव कार्यं कृतमस्ति। प्रसीदामि यत् एषः अस्माकम् उपराष्ट्रपतिपदस्य प्रत्याशी भविष्यति। श्री जगदीप धनखड़ः अस्माकं संविधानस्य उत्कृष्टं ज्ञानं धारयति। असौ विधायी विषयैः सम्यक्तया परिचितः अस्ति। अहं प्रत्येमि यत् एषः राज्यसभायाम् उत्कृष्टः अध्यक्षः भविष्यति। सहैव राष्ट्रियप्रगतिदृशा अपि सदनस्य कार्यान्वयनार्थं मार्गदर्शनं करिष्यति। जगदीप धनखड़ः एनडीए संयुतेः उपराष्ट्रपतिपदस्य प्रत्याशी घोषितः अस्ति। घोषणायाः पश्चात् तस्य पैतृकग्रामे झुंझुनू मध्ये प्रसन्नतायाः वातावरणं व्याप्तमस्ति। भारतेन कोविड महामार्याः विरोधे प्रवर्तिते युद्धे एकं नूतनं स्थानम् अधिगतमस्ति। भारतं 200 कोटिमितानां जनानां कोविड सूच्यौषधीकरणस्य उपलब्धिः प्रायशः अधिगता अस्ति। कोविड महामारीं विरुध्य प्रवर्तिते कोविड सूच्यौषधीकरणस्य अभियाने अधुना यावत् 0.9 कोटितः अपि अधिकानि सूच्यौषधीकरणानि वितरितानि सन्ति। कोविड सूच्यौषधीकरणस्य अभियानं देशे कोविड महामारीतः जनानां सुरक्षायाः एकः महत्त्वपूर्णः माध्यमः अस्ति। अस्य अभियानस्य निरन्तरम् उच्चस्तरे समीक्षा अपि विधीयते। राष्ट्रव्यापी कोविड सूच्यौषधीकरणस्य अभियानं 21-2000 तमे वर्षे जनवरी मासस्य 16 दिनाङ्के प्रारब्धम् आसीत्। उत्तरप्रदेशे जालौन जनपदस्य उरई इत्यस्य कैथेरी ग्रामे बुन्देलखण्ड एक्सप्रेसवे इति राजमार्गस्य उद्घाटनावसरे प्रधानमन्त्री उक्तवान् यत् अधुना राज्यस्य प्रतिक्षेत्रेषु विकासः सम्प्राप्तः अस्ति। एतेन उक्तं यत् इत्थं विकासकार्येषु असन्तुलनम् अपि समाप्यते। एतदपि एकपक्षतः सामाजिक न्यायः अस्ति। श्री मोदी उक्तवान् यत् विधि व्यवस्था सम्पर्कश्चेति क्षेत्रद्वयं तादृशं क्षेत्रमासीत् यत्र राज्यं विकासपथे पश्चवर्ती जायते स्म, किन्तु सम्प्रति एतस्मिन् क्षेत्रद्वये अपि परिष्कारः जातः अस्ति। एषः उक्तवान् यत् यादृशः विकासः अधुना विधीयते तादृशः विकासः विगत 70 वर्षेषु अपि नैव जातः। एक्सप्रेसवे इति राजमार्गस्य निर्माणे 15,814 रूप्यकाणि व्ययीकृतानि सन्ति। देशस्य विकासपरियोजनाः उल्लेखयन् प्रधानमन्त्री उक्तवान् यत् गतिशक्तिः इति प्रमुखयोजनया साकम् 21 शताब्द्याः देशनिर्माणं विधीयते। श्रीमोदी एतदपि उक्तवान् यत् वर्तमानराज्यसर्वकारेण याः परियोजनाः प्रारब्धाः आसन् तेन ताः परिपूरिताः सन्ति। ये एक्सप्रेसवे यहां सिर्फ वाहनों को गति देगा इतना ही नहीं है, बल्कि ये पूरे बुंदेलखंड की औद्योगिक प्रगति को भी गति देने वाला है। इसके दोनों तरफ, इस एक्सप्रेस हाईवे के दोनों तरफ अनेक उद्योग स्थापित होने वाले हैं। यहां भंडारण की सुविधाएं, कोल्ड स्टोरेज की सुविधाएं बनने वाली है। बुंदेलखंड एक्सप्रेसवे की वजह से इस क्षेत्र में कृषि आधारित उद्योग लगाने बहुत आसान हो जाएंगे। खेत में पैदा होने वाली उपज को नए बाजारों में पहुंचाना आसान होगा। बुंदेलखंड में बन रहे डिफेंस कॉरिडोर को भी इससे बहुत मदद मिलेगी। तत्रत्य क्षेत्रस्य जलसमस्याम् उल्लेखयन् प्रधानमन्त्री उक्तवान् यत् हर घर जल
इति प्रतिगृहं जलम् इत्याख्यया योजनया साकम् अनेन सेचन परियोजनाभिः बुन्देलखण्डस्य नैकाः समस्याः समाप्स्यन्ते। निज संबोधने मोदिना योगी सर्वकारस्य कार्यशैली अपि प्रशंसिता। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी वृक्षारोपणम् अपि कृतवान्। अथ च प्रधानमन्त्री अस्मिन् अवसरे एकस्याः प्रदर्शन्याः अवलोकनम् अपि कृतवान्। कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयेन सद्य एव प्रतिष्ठिताः महाकवि कालिदास संस्कृत वृत्ति राष्ट्रीय पुरस्काराः सन्ति घोषिताः। अस्य वर्षस्य कृते एते पुरस्काराः विद्वत्त्रयाय प्रदास्यते। केरल वास्तव्याय साहित्यन्यायशास्त्रयोः विदुषे प्रोफेसर पी.सी. मुरलीमाधवन वर्याय वरिष्ठ विद्वान् इति श्रेण्यां 50,000 रूप्यकाणां पुरस्कारराशिः प्रदास्यते। महाराष्ट्रस्य युवविदुषे खगोल विज्ञान गणितादि शास्त्र निष्णाताय डॉक्टर वेंकटेश्वर पै वर्याय 25,000 रूप्यकाणां सम्मानराशिः प्रदास्यते। सहैव अन्ताराष्ट्रिय संस्कृत सेवा वृत्तिने न्यूयॉर्क वास्तव्याय प्रोफेसर अरिन्दम चक्रवर्ती वर्याय 50,000 रूप्यकाणि पुरस्कारत्वेन प्रदास्यन्ते। संसदः प्राविट् सत्रतः पूर्वं ह्यः लोकसभाध्यक्षः ओम बिर्ला सदनस्य सुचारु सञ्चालनस्य कृते विभिन्नदलानां नेतृभिः साकं सर्वदलीयम् उपवेशनम् आचरितवान्। राजनीतिकदलानां नेतृभिः लोकसभाध्यक्षाय सदनस्य सुचारु सञ्चालनस्य कृते पूर्णसहयोगस्य आश्वासनम् अपि प्रदत्तम्। श्री बिर्ला सांसदान् निवेदितवान् यत् राष्ट्रीयविषयेषु जनहितप्रकरणेषु च ते स्वस्थचर्चां कुर्युः। एतेन प्रोक्तं यत् लोकसभायाः सुचारु सञ्चालने सर्वैः दलैः पूर्णसहयोगः प्रदेयः। ईरान देशेन पूर्वविदेशमन्त्रिणा माइक पॉम्पियो सहितेन 61 अमेरिकीयजनानां विरोधे प्रतिबन्धस्य घोषणा विहिता। ईरान देशेन एतेषु सर्वेषु एकस्य असन्तुष्टस्य ईरान देशीय समूहस्य समर्थनस्य आरोपः आरोपितः। मुजाहिदीने खल्क नामकम् अमुं संघटनम् ईरान देशस्य आतंकी समूहः अस्ति घोषितः। पी.वी. सिन्धुः सिंगापुर ओपन बैडमिंटन टूर्नामेंट इति महिला एकल स्पर्धा श्रृंखला मालिकायाः अन्त्यचक्रं सम्प्राप्ता अस्ति। अन्त्यचक्रे अद्य पी.वी. सिन्धुः चीनदेशस्य वांग चीयी इत्यनया सह योत्स्यति। उपान्त्यचक्रे ह्यः सिन्धुः जापानस्य सायना कावाकामिं पराजितवती। अस्मिन् वर्षे एषः तृतीयः अवसरः अस्ति यदा सिन्धुः कस्यापि प्रतियोगितायाः अन्त्यचक्रं सम्प्राप्तास्ति। भारत इंग्लैंडयोः मध्ये तिसॄणाम् एकदिवसीय क्रिकेट स्पर्धानां श्रृंखलायाः अन्त्यचक्रीयं द्वन्द्वम् अद्य मैनचेस्टर इत्यस्य ओल्ड ट्रैफर्ड स्टेडियम इति क्रीडाङ्गणे क्रीडिष्यते। श्रृंखलायाम् उभे अपि दले एकैकाङ्कार्जनपूर्वकं समानतायां स्तः। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।